ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಗುರುರಾಯರು ಪರಿಹರಿಸಬೇಕು ಎಂದರೆ ಈ ಒಂದು ಮಂತ್ರವನ್ನು ಪಠಿಸಿ ರಾಯರೇ ಬಂದು ನಿಮ್ಮ ಎಲ್ಲ ಕಷ್ಟಗಳಿಗೆ ಪರಿಹಾರ ನೀಡುತ್ತಾರೆ प्राणतः क्लेशनाशाय गोविन्दाय नमो नमः ॐ श्रीगुरुराघवेन्द्राय नमः ॐ नमो वेङ्कटेशाय कामिता प्रदायिने प्राणतः क्लेशनाशाय गोविन्द shut गोविन्दाय नमो नमः श्रीगुरुराघवेन्द्राय नमः नमो वेङ्कटेशाय कामिताथा प्रदायिनी प्राणतः क्लेशनाशाय गोविन्दाय नमो नमः

微笑。 नमो वेङ्कटेशाय कामितार्प्राप्रदायिने प्राणतः क्लेशनाशाय गोविन्द Sha.